కామాక్షి కామాక్షి కరుణావిలాసిని కామాక్షి కరుణావిలాసిని కామకోటి పీఠవాసిని సంజీవిని కామకోటి పీఠవాసిని కామాక్షి కరుణావిలాసిని కామకోటి పీఠవాసిని సంజీవిని కామకోటి పీఠవాసిని మందహాసిని మందహాసిని మధుర భాషిణి మందహాసిని మధుర భాషిణి చంద్రలోచని శాప విమోచని చంద్రలోచని శాప విమోచని భవతారిణి పరిపూర్ణి భవతారిణి పరిపూర్ణి సకల లోక సౌఖ్యకారణి సంజీవిని కామకోటి పీఠవాసిని కృష్ణ సోదరి కృష్ణ సోదరి కనక సుందరి కృష్ణ సోదరి కనక సుందరి దివ్యమంజరి దేవ మనోహరి దివ్యమంజరి దేవ మనోహరి పరమేశ్వరి పంచాక్షరి పరమేశ్వరి పంచాక్షరి ఆనందజ్ఞాన అమృత సాగరి సంజీవిని కామకోటి పీఠవాసిని కామాక్షి కరుణావిలాసిని కామకోటి పీఠవాసిని సంజీవిని కామకోటి పీఠవాసిని तद्दोष परिहारार्थं सर्व
विघ्नेश्वर आवाहयामि विघ्नेश्वर पुष्पमालां समर्पयामि सुखाय नमः ओम एकदन्ताय नमः ओम कपिलाय नमः ओम गजकर्णकाय नमः ओम लंबोदराय नमः ओम विकट ओम गजाननाय नमः ओम वक्रतुण्डाय नमः ओम शूर्पकर्णाय नमः ओम हेरंगाय नमः ओम स्कंदपूर्णाय नमः ओम सिद्धिविनायक स्वामिने नमो नमः
समय भगवानस्य चारकर्म नामकरण अन्नप्राशन सौर मनोह चिकादते स्वादी विद्वादे प्रेधा प्रयाण विद्वादे प्रभुतं पुरस्कार कौशिक्वा भगवरत समेता वर्ते श्रद्धम कौशिक्वा भगवरत समेता मेधां ते देवः सविता अतिथो मेधा देवी सरस्वती मेधान्ते अश्नौ देवा आनन्दा सरस्वता क्षेत्रे वा निर्वृत्यै वा गृहमञ्चामि वर्णस्य भाषा क्षेत्रे वा निर्वृत्यै वा गृहमञ्चामि वर्णस्य भाषा अनागसब्रह्मणे त्वागराविश्वेदे द्यावा पृथिवी भुवे इमे शब्दे अग्निस्सहाद्रसुषव्याः पृथिवी सहवति
सूर्यं ऋषे सविता क्षुरेण सोमस्य राज्ञः वरुणस्य विद्वान् तेन ब्रह्माणः तपतेदम् अस्य आयुष्मान् जरदट्टिः यत्सासद् अयं ध्रुवशर्मा
इदं रजतपात्रम् आच्छादनार्थम् इदं वस्त्रयुगलम् आच्छादनार्थम् इदं पुण्यफलदं उपशान्तिं समे पूर्वपुरुषोदानक्षत्रे फलासु जातस्य जातकर्म नामकरण अन्नप्राशन चौल उपनयन कर्माङ्गपूते अस्मिन् आप्युदयिके सत्यवसु संज्ञकानां विश्वेषां देवानां कृत्यर्थं सत्यवसु संज्ञकानां विश्वेषां देवानां कृत्यर्थं नान्विमुख जनकस्य सवितामहि पितामहि मातॄणां कृत्यर्थं जनकस्य सवितामहि पितामहि मातॄणां कृत्यर्थं जनकस्य सपितामह पितामह पितॄणां कृत्यर्थं जनकस्य सपितामह पितामह पितॄणां कृत्यर्थं जनकस्य सपत्नीक मातामह मातुः पितामह मातुः प्रपितामहानां कृत्यर्थं जनकस्य सपत्नीक मातामह मातुः पितामह
ಬದಲ ಓಕೆ ಓಕೆ ಓಕೆ
दीर्घम् आयुः बृहस्पतिः रागच्छते वासः वासः अवाम वीणाम् अभुजस्मिताभाः शतजीव शब्दः सुगच्छाः आदित्य कोशं उप संविगस्व मरीषं वासः अभिधाः स्वस्तये अभिमुरावीणाम् अभुजस्मिताभाः शतजीव शरदः स्वरूपं पुनरीणः आदावे இந்த பையன் இப்படிதான் வேஷ்டி கட்டிக்கணும். மேலே இன்னொரு வஸ்திரம் இன்னொரு இருக்கக்கூடாது. அதனால சாஸ்திரம் மந்திரத்தினால வேஷ்டி இனிமே இந்த வேஷ்டி தான் இந்த மாதிரி வேஷ்டி கட்டிக்கணும். மந்திரத்தில் अमावस्यं वसनं जरिष्णो हरिदं वाची अचिनं वदेहम् आगंद्रा समदन्महे रसवत्यं विलोकना अरिष्टाः सञ्चरेणिः स्वस्ति समुद्रात् येभिः सवित्वं वितरोणः आयन्ने हस्तं अग्रभीते ईशाते हस्तं अग्रभीते अध्यमाते हस्तं अग्निः आचार्यः हरिद्रामी युवशर्मण्ये सोमानत्वा हरिद्रामी युवशर्मण्ये सवित्रेत्वा हरिद्रामी युवशर्मण्ये सरस्वतीत्वा हरिद्रामी युवशर्मण्ये नृत्यवेत्वा हरिद्रामी युवशर्मण्ये यमागत्वा हरिद्रामी युवशर्मण्वा हरिद्रामी
सरसः मेधा सप्तऋषयः ददुः मेधा मह्यं प्रजापतिः मेधाम् अग्निः ददातु मे स्वाहा अंगिरभ्यः अन्नो अग्ने वरुणस्य विद्वान् देवस्य हेणः अव यास्येष्ठाः यजिष्ठः पण्डितमः शोभुजानः विश्वाः वेशागुंसि ब्रह्मबुद्धि अस्मत् स्वाहा अग्निवरुणाभ्याम् इदं मम सत्पन्नः अग्नेः अमरोभव भूति वेदिष्ठः अस्याः उषसः युष्टो अवयक्ष्मणः वरुणं प्रदानः वीहि वृणीकं सहवोनः एधि स्वाहा अग्निवरुणाभ्याम् एतत्कर्म समर्थ्यर्थम् सरस्वती अन्नमध्यस्थाः देवसवितः आसावीः
ಆಚಾರ್ಯ ಸಂತಿ ಅದು ಮೇಲೆ ಉಟ್ಕಾಂತ ಭಗವಂತ ಆಚಾರ್ಯ ಸಂತಿ ಆತ್ಮತ್ಯೋಷಂ हे गुरु स्वागतम् इदं ते पाद्यम् गुरु ब्रह्मा गुरु विष्णुः गुरुदेवः महेश्वरः गुरु साक्षात् परब्रह्म तस्मै श्री गुरवे नमः गुरवे सर्वलोकानां विषये भवरोगिणां निधये सर्वविद्यानां श्री दक्षिणा मूर्तये नमः गुरु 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 शरणारविन्दाभ्यां नमः हे गुरु सावित्री भो अनुब्रूहि
उपशान्तये ॐ भूः ओम सुरः ओम महः ओम जनः ओम तपः ओम सत्यम ओम वत्सविदुः वरेण्यं भर्गः देवस्य धीमहि यो यो नः प्रचोदयात् ओमावः शिववीरसः अमृतं ब्रह्म भूर्भुवस्सुतो मम राइट चेकिंग राइट yours right मम उपात्त समस्त विविध क्षयत्वाद श्री परमेश्वर प्रीत्यर्थं प्रातः संध्यादानं करिष्ये अन्वस्तु स्वाहा समिदसि समेधिषीमहि स्वाहा तेजोसि तेजः शर्मा नाम